भवतां सर्वेषां संस्कृत ईपीजी पाठशालायां स्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः राष्ट्रीयसंस्कृतसंस्थानस्य वेदव्यासपरिसरे व्याकरणम् अध्यापयामि। अधुना महाभाष्ये पश्पशान्निकगत शब्दानुशासनशब्दविचारमधिकृत्य आदौ पश्यामः। महाभाष्यस्य पश्पशान्निके प्रथमं वाक्यं वर्तते अथ शब्दानुशासनम् इति। वाक्यमिदं श्रुत्वैव मनसि विचिकित्सा समुदेति, कस्य इदं वचनम् इति, भाष्यकारस्य उत वार्तिककारस्य इति। तत्र आदौ भाष्यस्य लक्षणम् उच्यते। सूत्रार्थो वर्ण्यते यत्र वाक्यै सूत्रानुसारिभिः स्वपदानि च वर्ण्यन्ते भाष्यं भाष्यविदो विदुः इति भाष्यलक्षणं। तदनुसारेण अथ शब्दानुशासनम् इति वचनस्य व्याख्यानं करोति अत्र भाष्यकारः स्वयमेव। इदम् अथ शब्दानुशासनम् इति इदं वाक्यं कस्य इति प्रश्नः, वार्तिककारस्य उत भाष्यकारस्य इति। इदं वचनं भाष्यकारस्य इति व्यवस्थाप्यते। अत्र शास्त्रप्रयोजनाधिकरणे भाष्यवचनमस्ति अथ शब्दानुशासनम् इति। केचन इदं वचनं वार्तिककारस्य कात्यायनस्य इत्यभिप्रयन्ति, तत् सुतराम् असत्। इदं वचनं भाष्यकारस्य इति केचन अभिप्रयन्ति। युक्तञ्च एतत्, यतः प्रदीपे कैयटेन इत्थमुक्तं स्ववाक्यं व्याख्यातुं तद् अवयव अथ शब्दं तावद् व्याचष्टे अथ इत्ययम् इति। अतः अयं विषयः स्पष्टतामेति अथ शब्दानुशासनमिति वचनं भाष्यकारस्य इति। किञ्च यदि अथ शब्दानुशासनमिति वचनं कात्यायनस्य स्यात् न तु भाष्यकारस्य, तदा भाष्ये अथ इत्ययं शब्दः इति अथ शब्दस्य इति शब्दपरत्वेन अथ शब्दस्य स्वरूपपरत्वे व्यवस्थापितत्वात् तस्य अथ शब्दस्य मङ्गलार्थत्वं न स्यात् इति न्यूनता स्यात् भाष्यस्य। अतः तद्वचनं भाष्यकारस्य इत्येव मन्तव्यं, न तु वार्तिककारस्य। ततः परम् अथ शब्दानुशासनम् इत्यत्र पदद्वयं वर्तते, अथ शब्दानुशासनम् इति। तत्र अथ शब्दस्य प्रयोजनद्वयमुच्यते। अत्र व्याकरणस्य साक्षात् प्रयोजनं भवति शब्दानुशासनं, तदेव अनेन वाक्येन प्रतिपाद्यते अथ शब्दानुशासनम् इति। प्रयोजनस्य प्रयोजनानि तु रक्षोहादीनि। अत्र अथ इत्ययं शब्दः अधिकारार्थकः। अधिकारो नाम प्रस्तावः अर्थात् प्रारम्भः इति। अत्र वाक्ये यो अथ शब्दः अस्ति सः प्रयोजनवाची, न तु अभिधेयवाची। एवञ्च अधिकारार्थः इति वचनस्य अधिकारद्योतनम् अर्थः भवति। अधिकारः प्रयोजनं यस्य सः अधिकारार्थः इति अत्र विग्रहः बोध्यः। अत्र अथ शब्दः अधिकारद्योतकः। वाचकसमभिव्याहाराभावेपि घटश्च पटश्च इत्यादाविप समुच्चयद्योतकच्चकारवत् अस्य द्योतकत्वं बोध्यम्। अथ इत्यस्य शब्दस्य वाचकपदसमभिव्याहाराभावेपि अस्य द्योतकत्वं सङ्गच्छते। एवञ्च अधिकारद्योतनाय अथ शब्दः अत्र प्रयुक्तः। उपसर्गातिरिक्तानां निपातानां वाचकत्वं द्योतकत्वं च स्वीक्रियते। साक्षात् क्रियते इत्यादौ कर्मणि लकारसाधनाय क्रीधातोरेव साक्षात्काररूपार्थे शक्ति स्वीक्रियते। क्रीधातोरेव साक्षात्काररूपार्थे शक्तिरस्तीति द्योतनाय साक्षात् शब्दः तत्र प्रयुज्यते। अन्यथा साक्षात् शब्दस्य साक्षात्कारार्थे शक्त्यभावे कर्मणि लकारो न स्यात्। एवञ्च निपातानां द्योतकत्वात् अत्रापि अथ शब्दस्य अधिकारद्योतकत्वमेव। अतः अस्य द्वितीयं प्रयोजनम् अथ शब्दः माङ्गलिकः। तस्य अथ शब्दस्य अपरमपि प्रयोजनं वर्तते, तच्च ओङ्कारश्चाथ शब्दश्च द्वावेतौ ब्रह्मणः पुरा कण्ठं भित्त्वा विनिर्यातौ तस्मात् माङ्गलिकावुभौ इत्यभ्युक्तोक्तरीत्या ओङ्कार अथ शब्दयोः स्वत एव माङ्गलिकत्वम् अवबुध्यते। प्रकृते अयम् अथ शब्दः मङ्गलरूपः मङ्गलार्थः आदौ अत्र पठितं वर्तते भाष्यकारेण। एवञ्च अत्र अथ शब्दस्य प्रयोजनद्वयं सिद्धम्। एकम् अधिकारद्योतनम् अपरं तावत् मङ्गलाय च।
स्वयमेव मङ्गलरूपः सन् मङ्गलम् अत्र प्रस्तौति अयम् अथ शब्दः इति तात्पर्यम्। एका क्रिया व्यर्थकरी बभूव इति न्यायेन अस्य अथशब्दस्य उभयार्थकत्वम् अत्र बोध्यम्। एतावता अथशब्दानुशासनम् इति वाक्यान्तर्गत अथशब्दस्य अर्थः कः तथा च तस्य किं प्रयोजनम् इति च निरूपितम्। एतदुत्तरं शब्दानुशासनम् इति शब्दस्य अर्थः कः, तत्र कः समासः, तत्र समासः युक्तो वा न वा इत्येते विचाराः अत्र प्रस्तूयन्ते। शब्दानुशासनम् इत्यत्र षष्ठी तत्पुरुषसमासः कृतः वर्तते। शब्दानाम् अनुशासनं शब्दानुशासनम् इति। तत्र समासश्रवणोत्तरं प्रश्नः मनसि जायते, अत्र या षष्ठी वर्तते सा कर्मणि षष्ठी, कर्तृकर्मणो कृति इति सूत्रं वर्तते। तेन सूत्रेण कृदन्तेन योगे कर्तरि तृतीयां बाधित्वा षष्ठी तथा कर्मणि द्वितीयां बाधित्वा षष्ठी च विधीयते। कर्तरि कर्मणि च षष्ठी विधीयते तत्तत् कारकप्रयुक्तविभक्तिं बाधित्वा। कदा कृदन्तेन योगे सति तर्हि अणु उपसर्गपूर्वक शास् धातो ल्युट् प्रत्यये कृते अनुशासनमिति रूपं कृदन्तं भवति एतत्। अनेन कृदन्तेन योगे शब्दानाम् इत्यत्र कर्मणि षष्ठी प्राप्नोति। पाणिनिः शब्दान् अनुशास्ति। पाणिनिः अत्र अनुशासनक्रियायां कर्ता। शब्दाश्च कर्म भवन्ति, अतः शब्दानां कर्मकारकत्वात् अत्र कर्मणि द्वितीयां बाधित्वा षष्ठी प्रवृत्ता वर्तते। कर्तृकर्मणो कृति इति सूत्रेण अनुशासनमिति कृदन्तेन योगस्य सत्वात्। तथा च शब्दानाम् अनुशासनं शब्दानुशासनम् इति समासः सिद्धः। परन्तु अत्र प्रश्नः अयं, कथमत्र समासः कृतः, समासस्तु अत्र अयुक्तः इति प्रश्नः। कथम् अयुक्तः अयम् अत्र समासः इति चेदुच्यते, कर्मणि च इत्येकं सूत्रं वर्तते। इदं सूत्रं षष्ठीसमासनिषेधकं सूत्रम्। आपाततः अस्य अर्थं पश्यामश्चेत् कर्मणि या षष्ठी सा न समस्यते इत्यर्थः भाति। प्रकृते शब्दानाम् इत्यत्र कर्मणि षष्ट्याः विधानात् तर्हि कर्मणि च इति सूत्रेण समासनिषेधः अत्र प्रवर्तते। कर्मणि च इति सूत्रे न निर्धारणे इत्यस्मात् सूत्रात् न इति पदम् अनुवर्तते, षष्ठी इति सूत्रम् अनुवर्तते च। एवं च कर्मणि या षष्ठी सा न समस्यते इत्यर्थप्रतीत्या अत्रापि तेन सूत्रेण षष्ठीसमासाभाव एव वक्तव्यः। कथमत्र समासः कृतः इति प्रश्नस्य आशयः। वस्तुतः कर्मणि च इति सूत्रस्य कर्मणि या षष्ठी सा न समस्यते इत्यर्थो न। तर्हि को अर्थः तस्य सूत्रस्य वस्तुतः इति चेत् अत्र च शब्दः इत्यर्थकः। कर्मणि इति वक्तव्ये कर्मणि च इत्युक्तम्, इत्यर्थे च शब्दः प्रयुक्तः। एवं च कर्मणि इति पदं प्रयुज्य या षष्ठी प्राप्ता सा षष्ठी न समस्यते इति तस्य सूत्रस्य अर्थः भवति। तर्हि तत्र कृदन्तेन योगे कर्मणि षष्ठी विधानाय द्वे सूत्रे वर्तेते। एकं तावत् कर्तृकर्मणो कृति इति सूत्रम्, अपरं तावत् उभयप्राप्तौ कर्मणि इति। कर्तृकर्मणो कृति इति सूत्रेण कृदन्तेन योगे कर्तरि कर्मणि च षष्ठी भवति इति कथ्यते। उभयप्राप्तौ कर्मणि इति सूत्रेण तावत् यत्र यस्मिन् वाक्ये कृदन्तेन योगे कर्तरि च षष्ठी विभक्तिः प्रवर्तते कर्मणि च षष्ठी विभक्तिः प्रवर्तते तत्र कर्मण्येव षष्ठी कार्या इति बोधयति इदं सूत्रम्। एवं च कर्तरि कर्मणि च उभयत्रापि षष्ट्यां विभक्तौ प्राप्तायां कर्मवाचकादेव षष्ठी कर्तव्या न तु कर्तृवाचकात् इति कथयति इदं सूत्रम्। अतः यस्मिन् वाक्ये कृदन्तेन योगे कर्तृवाचकं पदं च समभिव्याहृतं कर्मवाचकपदं च समभिव्याहृतं तत्र कर्मवाचकादेव षष्ठी न तु कर्तृवाचकात् इत्यर्थः लब्धः। तर्हि अस्य सूत्रस्य किम् उदाहरणम्, आश्चर्यः गवां दोहः अगोपेन इति। तर्हि दोहनक्रियायाम् अगोपः कर्ता, गौः कर्म। तर्हि अत्र कर्तृवाचकं पदं च प्रयुक्तं कर्मवाचकं च पदं प्रयुक्तं। दोहः इति कृदन्तसमव्याहारश्च वर्तते। अतः अस्मिन् वाक्ये उभयत्रापि कर्तृवाचकादपि कर्मवाचकादपि कर्तृकर्मणो कृति इति सूत्रेण षष्ठी प्राप्ता। परन्तु उभयप्राप्तौ कर्मणि इति सूत्रेण यत्र उभयोः प्राप्तिरस्ति कर्तृवाचकात् कर्मवाचकादपि षष्ट्याः प्राप्तिरस्ति तत्र कर्मवाचकादेव इति कथनेन अगोप इति कर्तृवाचकात् षष्ठी विभक्तिर्न, कर्मवाचकात् गोशब्दादेव षष्ठी विभक्तिः। अतः तत्र अगोपशब्दात् तृतीया विभक्तिः प्रवर्तते कर्तुः अनभिहितत्वात्। अतः अगोपेन गवां दोहः आश्चर्यः इति प्रयोगः सिद्ध्यति। एवं च कर्मणि च इति सूत्रेण शब्दानुशासनम् इत्यत्र समासनिषेधः भवितुं नार्हति। कारणं किं, कर्मणि च इति सूत्रेण कर्मणि इति पदं यत्र प्रयुज्य षष्ठी विधीयते
सा षष्ठी न समस्यते इति कारणात् उभयप्राप्तौ कर्मणि इति सूत्रे एव कर्मणि इति पदं प्रयुज्य षष्ट्याः विधानं वर्तते। एवं च उभयप्राप्तौ कर्मणि इति सूत्रेण यत्र कर्मणि षष्ठी विहिता सा षष्ठी एव न समस्यते इति तस्य सूत्रस्य अर्थः सिद्ध्यति। प्रकृते शब्दानाम् अनुशासनम् इत्यत्र शब्द इत्यस्मात् शब्दात् कर्मवाचकात् षष्ठी विभक्तिः उभयप्राप्तौ कर्मणि इति सूत्रेण न प्राप्ता, अपितु कर्तृकर्मणो कृति इति सूत्रेणैव प्राप्ता। यतोहि अत्र कर्तृपदसमव्यवहारो नास्ति अस्मिन् वाक्ये। यदि कर्तृपदसमव्यवहारः स्यात् तर्हि उभयप्राप्तौ कर्मणि इति सूत्रेण अत्र कर्मवाचका षष्ठी प्राप्ता इति वक्तुं शक्या, परन्तु अत्र कर्तृपदसमव्यवहारो नास्ति, अतः केवल कर्मवाचकं पदं प्रयुक्तं वर्तते, अतः कर्तृकर्मणो कृति इति सूत्रेण कर्मणि षष्ठी प्रवृत्ता। एवं च यस्मिन् वाक्ये केवलं कर्तृपदं प्रयुक्तं तत्र कर्तृकर्मणो कृति इति सूत्रेण समासः, यस्मिन् वाक्ये केवलं कर्मवाचकं पदं प्रयुक्तं तत्र कर्तृकर्मणो कृति इति सूत्रेण षष्ठी विभक्तिर्भवति। तर्हि तस्य उदाहरणं कृष्णस्य कृतिः इति कर्तरिषष्ट्याः उदाहरणं। जगतः कर्ता इत्यत्र कर्मणि षष्ट्याः उदाहरणम् इदं भवति। अत्र वाक्ये कृष्णस्य कृतिः इत्यत्र कर्मवाचकं पदम् अप्रयुक्तम्, अतः कर्तरिषष्ठी तत्र प्राप्ता। जगतः कर्ता इत्यत्र कर्तृवाचकं पदम् अप्रयुक्तम्, अतः तत्र कर्मवाचका षष्ठी विभक्तिः जगतः कर्ता इति प्रयोगः सिद्ध्यति। यत्र उभयं प्रयुक्तं कर्तृवाचकं पदं कर्मवाचकं तत्र कर्मण्येव षष्ठी भवति उभयप्राप्तौ कर्मणि इति सूत्रेण। एवं च प्रकृते शब्दानुशासनम् इत्यत्र शब्दानाम् अनुशासनम् इत्यत्र उभयप्राप्तौ कर्मणि इति सूत्रेण षष्ठी विभक्तिर्न, अपितु कर्तृकर्मणो कृति इति सूत्रेणैव षष्ठी विभक्तिः। अतः कर्मणि च इति सूत्रेण उभयप्राप्तौ कर्मणि इति सूत्रेण या षष्ठी विहिता तस्याः षष्ट्याः एव समासनिषेधात् अत्र स च समासनिषेधो न प्रवर्तते, समाससूत्रां प्रवर्तते। अतः शब्दानुशासनम् इति यः प्रयोगः कृतः सः साधुरेव। एवं च शब्दानुशासनम् इति शब्दे समासः सूपपन्नो भवति। ततः परम् अत्र शब्दानुशासनम् इति पदान्तर्गत शब्दशब्दस्य अर्थः कः इति प्रश्नः जायते। शब्दानाम् अनुशासनं कर्तव्यम् इत्युक्ते आरम्भणीयं, शब्दानाम् अनुशासनम् आरम्भणीयम् इत्युक्ते समासप्रविष्टपूर्वपदार्थस्यापि बुद्ध्या प्रविभागात् अत्र को नाम शब्दः इति प्रश्नः समुपजायते। राजपुरुषः अयम् इति कथिते कस्य राज्ञः पुरुषः इति प्रश्नः जायते। तथैव अत्र शब्दानाम् अनुशासनं कर्तव्यम् इत्युक्ते केषां शब्दानाम् इत्याकाङ्क्षा मनसि जायते। शब्दशब्दस्य समानशब्दत्वात् लोकव्यवहारे तन्त्रीजनितध्वनौ पशुपक्षिजनितध्वनिषु च अपभ्रंशेषु च शब्दशब्दस्य प्रयोगदर्शनात् तेषामपि अनुशासनप्रसङ्गः स्यात् इति मत्वा अयं प्रश्नः। तर्हि को अर्थः शब्दशब्देन कः ग्राह्यः इति प्रश्नः इदानीं मनसि तिष्ठति। अस्य प्रश्नस्य समाधानम् उदीरितं भाष्यकारेण लौकिकानां वैदिकानां च इति। लोके भवाः लौकिकाः, वेदे भवाः वैदिकाः इत्यर्थः। तथा च लोकप्रयुक्तानां शब्दानां वेदे प्रयुक्तानां शब्दानां च अत्र अनुशासनं कर्तव्यम् अथ क्रियते इत्यर्थः सम्पद्यते। लौकिकशब्दे लोकसर्वलोकाभ्यां ठञ् इति सूत्रेण ठञ् प्रत्ययः अत्र बोध्यः, अथवा लौकिकवैदिकशब्दयोरुभयोरपि भवार्थे अध्यात्मादिगणप्रविष्टत्वात् अध्यात्मादिभ्यष्ठञ् इति सूत्रेण ठञ् प्रत्ययो वा बोध्यः। परब्रह्म विहाय सर्वपदार्थस्य लोके एव अन्तर्भावात् वेदस्यापि लोके एव अन्तर्भावात् तस्य पृथग् उपादानं प्राधान्यख्यापनाय। लौकिकानां शब्दानां तु याज्ञे कर्मण्येव अपभ्रंशोच्चारणं परिहरणीयं, वैदिकानां शब्दानां तु सर्वत्र अपभ्रंशोच्चारणं परिहरणीयम् इति वैदिकशब्दानां लौकिकशब्देभ्यः प्राधान्यं वर्तते। अतः एतादृशप्राधान्यख्यापनाय यद्यपि वैदिकाः शब्दाश्च लौकिका एव भवन्ति तथापि तेषां प्राधान्यख्यापनाय पृथग् उपादानं कृतं वर्तते वैदिकानां च इति। अथवा भाषाशब्दानामेव लौकिकत्वम् इत्यभिप्रायेण लौकिकानां वैदिकानाम् इति पृथक् कथनं वर्तते। के लौकिकाः शब्दाः, कानि पदानि लौकिकस्य उदाहरणम् इति चेदुच्यते। के ते लौकिकाः शब्दाः इति चेदुच्यते तत्र लौकिकास्तावत् गौः, अश्वः, पुरुषः, हस्ती, शकुनिः, मृगः, ब्राह्मणः इत्यादयः। वैदिकशब्दानाम् उदाहरणं के वैदिकाः शब्दाः इति चेत् अत्र भाष्यकारेण उक्तं वैदिकास्तावत्
शन्नो देवीरविष्टय आपो भवन्तु पीतये इषेत्वोर्जेत्वा अग्निमीले पुरोहितम् अग्न आयाहि वीतये इत्यादयः मंत्राः। एवं च लोकप्रयुक्तानां गौः अश्वः पुरुषः हस्ती शकुनिः मृगः ब्राह्मणः इत्यादीनां शब्दानां वेदे प्रयुक्तानां शन्नो देवीरविष्टये इत्यादीनां च शब्दानां च अत्र अनुशासनं क्रियते इत्यर्थः सम्पद्यते। तदुत्तरं मनसि विचिकित्सा समुदेति को नाम शब्दः, शब्दस्य लक्षणं किम् इति, कः शब्दशब्दवाच्यो भवति इति प्रश्नस्य आशयः अमुं विषयमधिकृत्य इतः परं प्रस्तूयते। शब्दलक्षणं, शब्दलक्षणजिज्ञासा। भाष्यकारेण तत्र प्रश्नः उद्भावितः, अथ गौरित्यत्र कः शब्दः इति। प्रश्नस्य अयम् आशयः शब्दार्थयोः लोके अभेदेन व्यवहारः दृश्यते। यथा पुरोवर्तिनं पदार्थं दृष्ट्वा तद्वाचकजिज्ञासायां जातायाम् अस्य गौः इति संज्ञा इति व्यवहारः न दृश्यते, अपितु अयं गौः इति व्यवहारः दृश्यते। अर्थात् सन्निहितमुद्दिश्य तादात्म्येन शब्दविधेयत्ता प्रतीतिः वर्तते। एवं च गौः इति शब्दश्रवणोत्तरं जातिव्यक्तिगुणक्रियाभिः सह शब्दोऽपि बुद्धौ विषयत्वेन भासते। गुणक्रिययोः कथं शब्दजन्यबोधे प्रतिभासः तयोः शब्दार्थत्वाभावात् इति चेदुच्यते गुणगुणिनोः क्रियाक्रियावतोश्च अभेदात् शब्दार्थयोश्च अभेदात् तद्भिन्नाभिन्नस्य इति न्यायेन शब्दाद् अभिन्नेन भासमाने गुणिनि क्रियावति च अर्थे अभेदेन भासमान गुणक्रिययोरपि शब्दजन्यबोधे प्रतिभासः भवति। एवं च गौः इति उच्चारिते जाति व्यक्ति गुणक्रियाभिः सह शब्दोऽपि बुद्धौ विषयत्वेन प्रतिभासते। अतः प्रतिभासमानेषु तेषु जाति व्यक्ति गुणक्रियाशब्देषु कः शब्दशब्दवाच्यः इति प्रश्नस्य अभिप्रायः। तत्र क्रमशः जाति द्रव्य गुणक्रियाणां शब्दशब्दवाच्यत्वं निरस्य शब्दस्य लक्षणं ब्रूते अत्र भाष्यकारः। तदेतदग्रे निरूप्यते। द्रव्यस्य शब्दशब्दवाच्यत्वनिरासः आदौ भवति। तत्र भाष्ये प्रश्नः कृतः, किं यत्तत् सास्नालाङ्गूलककुदकुरविषाण्यर्थरूपं सः शब्दः इति तन्निरासः क्रियते। नेत्याह द्रव्यं नाम तत्। किमर्थं द्रव्यं शब्दशब्दवाच्यो न इति चेत् द्रव्यं हि भिन्नेन्द्रियग्राह्यं शब्दस्तु सामान्यव्यतिरिक्तः सन् श्रोत्रेन्द्रियग्राह्यः भवति। अतः द्रव्यं शब्दशब्दवाच्यो न इति सिद्धं। तर्हि किं लक्षणं शब्दस्य? शब्दस्य निष्कृष्टं लक्षणम् आदौ उच्यते। तथा च शब्दस्य लक्षणं तु सामान्यव्यतिरिक्तत्वे सति श्रोत्रेन्द्रियग्राह्यत्वम् इति नागेशेन उद्योते भणितं। यो गुणः यदिन्द्रियग्राह्यः तन्निष्ठा जातिः तद्भावश्च तेनैव इन्द्रियेण गृह्यते इति न्यायेन शब्दस्य इव शब्दत्वस्यापि श्रोत्रेन्द्रियग्राह्यत्वात् श्रोत्रेन्द्रियग्राह्यत्वमात्रोक्तौ शब्दत्वेपि अतिव्याप्तिः स्यात्। अतः तद्वारणाय सामान्यव्यतिरिक्तत्वे सति इत्युक्तं। च सामान्यव्यतिरिक्तत्वे सति श्रोत्रेन्द्रियेण यद्गृह्यते सः शब्दः इति शब्दस्य लक्षणं पर्यवसन्नम्। एवं च द्रव्यं शब्दशब्दवाच्यं न, यतोहि तस्य श्रोत्रेन्द्रियग्राह्यत्वं नास्ति। किञ्च भिन्नेन्द्रियेण द्रव्यस्य ग्रहणस्य संभवात् स्पर्शनेन तथा चक्षुषा च द्रव्यविषयकज्ञानं जायते इति कारणात् द्रव्यं न श्रोत्रेन्द्रियग्राह्यम्। अतः शब्दलक्षणं द्रव्ये अनाक्रान्तं वर्तते। अतः द्रव्यं शब्दशब्दवाच्यं न इति सिद्धं। ततः परं क्रियायाः शब्दशब्दवाच्यत्वनिरासः। क्रियाया शब्दशब्दवाच्यत्वाशङ्का कृता भाष्यकृता यत्तर्हि तदङ्गितं चेष्टितं निमिषितं स शब्दः इति तन्निरासश्च अनेन वाक्येन क्रियते भाष्यकारेण। नेत्याह क्रिया नाम सा। पूर्वोक्तवत् सामान्यव्यतिरिक्तत्वे सति श्रोत्रेन्द्रियग्राह्यत्वमिति शब्दलक्षणत्वात् क्रियाया श्रोत्रेन्द्रियग्राह्यत्वात् न क्रिया शब्दशब्दवाच्या। ततः परं गुणस्य शब्दशब्दवाच्यत्वनिरासः। गुणस्य शब्दशब्दवाच्यत्वाशङ्का कृता भाष्यकृता यत्तर्हि तत् शुक्लः नीलः कपिलः कपोतः इति सः शब्दः इति तन्निरासश्च अनेन वाक्येन क्रियते। नेत्याह गुणो नाम सः इति। पूर्वोक्तवत् सामान्यव्यतिरिक्तत्वे सति श्रोत्रेन्द्रियग्राह्यत्वमिति शब्दलक्षणत्वात् गुणस्य श्रोत्रेन्द्रियभिन्नेन्द्रियग्राह्यत्वात् न गुणः शब्दशब्दवाच्यः। ततः परम् आकृतेः
अथवा जातेः शब्दशब्दवाच्यत्वनिरासः। आकृतेः शब्दशब्दवाच्यत्वाशङ्का कृता भाष्यकृता यत्तर्हि तत् भिन्नेष्वभिन्नं छिन्नेष्वछिन्नं सामान्यभूतं सह शब्दः इति तन्निराशश्च अनेन वाक्येन क्रियते नेत्याह आकृतिर्नाम सा इति। अत्र आकृतिशब्देन आकृतिव्यङ्ग्या जातिरपि ग्राह्या। भिन्नेष्वभिन्नम् इति कथनेन अस्याः एकत्वं बोध्यते। नानाघटाः सन्ति, सर्वेषु तेषु घटेषु घटत्वमित्येका जातिः वर्तते। एवं च भिन्नेषु भिन्नेषु पदार्थेषु सर्वत्र घटत्वस्य सत्वात् अनेकेषु पदार्थेषु वर्तते। अतः भिन्नेषु अभिन्नं सर्वेषु अपि घटेषु घटत्वं वर्तते। अतः अनेकानुगतत्वम् अस्य सिद्धम्। इदम् अनेकसमवेतत्वस्यापि उपलक्षणम् इति स्वीकर्तव्यं। तत्र इदं घटत्वं समवायसम्बन्धेन सर्वेषु घटेषु वर्तते। ततः परं छिन्नेषु अछिन्नम् इति कथनेन अस्याः नित्यत्वं बोध्यते। एकस्मिन् घटे नष्टे सति अपरस्मिन् घटे घटत्वजातेः सत्वात् तत्र घटत्वजातिः नित्या भवति। एवं च छिन्नेषु अछिन्नम् इति कथनेन नित्यम् इत्यर्थः लब्धः। एवं च अनेकानुगतं नित्यम् इति अर्थः लब्धः वर्तते। सामान्यभूतमित्यत्र भूतशब्दः उपमार्थे वर्तते। तेन सामान्यमिव इत्यर्थः लभ्यते इति कैयटः। नागेशस्तु भूप्राप्तौ इति चौरादिकं धातुमादाय निजभावे तप्रत्यये कृते भूतशब्दः निष्पद्यते इति अभिप्रैति। तेन भूतः इत्यस्य प्राप्तः इत्यर्थः। सामान्यभूतमित्यस्य तद्व्यञ्जकञ्च इत्यप्यर्थो बोध्यः। अन्यथा सामान्यशब्दस्य जातिमात्रपरत्वे जात्याकृतिव्यक्तयः पदार्थः इति गौतमसूत्रेण तस्यापि पदार्थत्वबोधनात् प्रत्यक्षादौ तद्भानाच्च तस्य शब्दत्वाशङ्कासमाधानाभावेन भाष्यस्य न्यूनता स्यात्। अतः भाष्यन्यूनतापरिहाराय तद्व्यञ्जक आकृतेरपि ग्रहणम् इति स्वीकर्तव्यं। पूर्वोक्तवत् सामान्यव्यतिरिक्तत्वे सति श्रोत्रेन्द्रियग्राह्यत्वम् इति शब्दलक्षणत्वात् आकृतेः श्रोत्रेन्द्रियग्राह्यत्वाभावात् न आकृतिः शब्दशब्दवाच्या। एवं च गौः इत्युच्चारिते सति प्रतिभासमानेषु अर्थेषु जातिद्रव्यगुणक्रियासु शब्दशब्दवाच्यत्वे निरस्ते शब्दशब्दवाच्यः कः इति प्रश्नः तथैव तिष्ठति। तदेतदत्र भाष्यवचनं कस्तर्हि शब्दः इति। भाष्योक्तं शब्दलक्षणं तावत् भाष्यवचनं तदर्थश्च निरूप्यते। भाष्यकारेण शब्दलक्षणम् इत्थं निगदितं येनोच्चारितेन सास्नालाङ्गूलककुदकुरविषाणिनां सम्प्रत्ययो भवति स शब्दः इति। उच्चारितेन इत्यस्य शारीरमारुताभिहत कंठादिस्थानैः अवयवद्वारा अभिव्यक्तेन इत्यर्थः। येन इति करणे तृतीया। येन प्रकाशितेन इत्यर्थः ग्राह्यः। अत्र स्फोटेन सास्नानिमतां ज्ञानं भवति इति सस्फोट एव शब्दः भवति। अस्यां भाष्यपङ्क्तौ स्फोटस्य अनुल्लेखात् तादृशार्थस्वीकारेण किञ्चित् प्रमाणमस्ति इति चेत् न। उत्तरवर्तिभाष्यमेव प्रमाणं। तत्र हि ध्वनेः शब्दत्वमुच्यते। यदि अस्याः भाष्यपङ्क्तेश्च ध्वनेः एव शब्दत्वे उत्तरभाष्यस्य पौनरुक्त्यं स्यात्। अतः अस्य भाष्यवचनस्य स्फोटपरकतया अर्थोन्नयनमेव युक्तम्। एवं च येन शारीरमारुताभिगतकण्ठादिस्थानैः अभिव्यज्य सास्नालाङ्गूलककुदखुरविषाणिनां सम्प्रत्ययः अर्थात् ज्ञानं भवति सः शब्दः इत्यर्थः सिद्ध्यति। स च स्फोट एव इति निर्णीयते। को नाम स्फोटः? स्फोटस्वीकारस्य का आवश्यकता इत्यमुं विषयमधिकृत्य एतदग्रे प्रस्तूयते। वैयाकरणाः वर्णव्यतिरिक्तस्य पदस्य वाक्यस्य वा वाचकत्वम् इच्छन्ति। अर्थात् पदस्फोटस्य वा वाक्यस्फोटस्य वा वाचकत्वम् इच्छन्ति इत्यभिप्रायः। का आवश्यकता आगता वर्णव्यतिरिक्तस्य वाचकत्वस्वीकारे इति चेदुच्यते। वर्णव्यतिरिक्तपदानाभ्युपगमे एकैकस्य वर्णस्य वाचकत्वं वा समुदायस्य वा इति प्रश्ने जाते उभयोरपि वाचकत्वं निरस्य स्फोटकस्य वाचकत्वं व्यवस्थाप्यते। प्रत्येकं वर्णस्य वाचकत्वनिरासः। वर्णानां प्रत्येकं वाचकत्वे द्वितीयवर्णोच्चारण अनर्थक्यं स्यात्। अर्थात् घटः इति शब्दे उच्चारिते सति कम्बुग्रीवादिमतः पदार्थस्य बोधो भवति। घट इत्यत्र घकार अकार टकार अकार विसर्गाः क्रमेण उपनिबद्धाः वर्तन्ते। एतेभ्यः वर्णेभ्यः कस्माद् वर्णात् कम्बुग्रीवादिमतः पदार्थस्य बोधः समुपजातः इति प्रश्ने घकारादयं जातः इति कथिते
अन्येषां वर्णानाम् आनर्थक्यं भवति। किञ्च प्रत्येकं वर्णानां वाचकत्वे द्वितीयवर्णोच्चारण आनर्थक्यं स्यात्, प्रथमवर्णेनैव तदर्थबोधात्। अतः प्रत्येकं वर्णानां वाचकत्वं नोपपद्यते। अस्तु, एते पञ्चापि वर्णाः मिलित्वैव कम्बुग्रीवादिमतः पदार्थस्य बोधम् अजनयन् इति वक्तुं शक्यते खलु इति चेत् समुदायस्यापि वाचकत्वनिरासः प्रस्तूयते। प्रत्येकं वर्णस्य अनर्थक्ये तु समुदायस्य वाचकत्वम् अङ्गीकर्तव्यं। वर्णसमूहस्यैव वाचकत्वे तत्र विकल्पद्वयम्, उत्पत्तिपक्षः अभिव्यक्तिपक्षः इति। अर्थात् उत्पद्यमानसमुदायः वाचकः इति, अभिव्यज्यमानसमुदायवाचकः इति विकल्पद्वयम्। प्रत्येकं वर्णम् उत्पद्यते इति पक्षे क्रमशः एव उत्पत्त्या यौगपद्येन उत्पत्त्यभावात् समुदायप्रसिद्धिः। अर्थात् घटः इति वर्णसमुदायेनैव कम्बुग्रीवादिमतः बोधः जायते इति कथिते, एतेषाम् उत्पत्तिः कथं क्रमेण इति कथिते, तर्हि गकारः उत्पन्नः, ततः परम् अकारः उत्पन्नः, अकारोत्पत्तिकाले गकारः यः उत्पन्नः सः नष्टः, अकारोत्पत्त्यनन्तरं टकारः उत्पन्नः, टकारोत्पत्तिकाले अकारः नष्टः, एवं टकारोत्तरवर्त्यकारः यदा उत्पद्यते तदानीं टकारः नष्टः, ततः परम् अकारः उत्पन्नः, ततः परं विसर्गः उत्पन्नः, विसर्गोत्पत्तिकाले अकारः नष्टः। एवञ्च एतेषां वर्णानां क्रमेण उत्पत्त्या पूर्वपूर्वनाशे उत्तरोत्तरोत्पत्तिः इति कारणेन एतेषां वर्णानाम् एकत्र समवस्थानं तु नैव सम्भवति। अतः वर्णसमुदायस्यैव अप्रसिद्धिर्भवति। अत्र वर्णानां समुदायः एव अत्र नास्ति इति तात्पर्यम्। अतः अत्र वर्णसमुदायः, उत्पन्नः वर्णसमुदायः एव अर्थबोधकः इति वक्तुं न शक्यते। अस्तु, अभिव्यक्तिपक्षं स्वीकुर्मः। अभिव्यक्तिपक्षे क्रमेण अभिव्यक्त्या अत्रापि सैव दोषः, समुदायः अप्रसिद्धो भवति। उत्पत्त्युत्तरं वा अभिव्यक्त्युत्तरं वा उत्पन्नाभिव्यक्त्योः ध्वस्तत्वात्। अतः उत्पद्यमानस्य समुदायस्य वा अभिव्यज्यमानस्य वा समुदायस्य वा वाचकत्वं नास्ति। अस्तु, तर्हि अत्र पुनः आक्षेपः कृतः, पूर्वपूर्ववर्णानुभवजन्य संस्कारसहकृतेन अन्त्यवर्णानुभवहेतुक एकस्मृत्युपारूढानां वाचकत्वमस्तु इत्याशङ्क्यते। अर्थात् यदा विसर्गस्य उच्चारणं भवति तस्मिन् विसर्गे गकार अकार टकार अकारादीनां वर्णानाम् उत्पत्त्यनुभवेन या स्मृतिः वर्तते, अनुभवपूर्विका या स्मृतिः, तत्स्मृत्युपारूढो भवति अयं विसर्गः। एतादृशपूर्ववर्णसहकृतं यद्विसर्गोच्चारणं तदेव अर्थबोधकं, कम्बुग्रीवादिमतः बोधकम् इति चेत् तदपि नास्ति। अत्र यादृशक्रमेण अनुभवः तादृशक्रमेणैव स्मृतिः भवति इति वक्तुं न शक्यते। अतः क्रमेण अनुभूतानां व्युत्क्रमेणापि स्मरणदर्शनात् सरः रसः इत्युभाभ्यामपि शब्दाभ्यां समानाकारकबोधः जायेत इति अनिष्टप्रसङ्गः। अतः यस्मिन् क्रमे अनुभवः जातः तस्मिन्नेव क्रमे स्मृतिर्भवति इति वक्तुं न शक्यते। अतः पूर्वपूर्ववर्णजनित अन्त्यवर्णे तत्स्मृतिवशात् अर्थस्य बोधो भवति इत्यपि वक्तुं न शक्यते। एवञ्च नापि प्रत्येकं वर्णानां वाचकत्वं नापि वा समुदायस्य वाचकत्वं। तर्हि अर्थबोधः कथं जायते इति प्रश्ने अस्याम् अवस्थायां स्फोटः इति कश्चन पदार्थः अङ्गीकर्तव्यः। यस्तावत् प्रत्यक्षविषयो नास्ति स च स्फोटः नित्यः एकः। तस्य स्फोटस्य नित्यत्वे सर्वदा अर्थप्रतीतिः स्यात् इति चेत् न। स्फोटः नादाभिव्यङ्ग्यः एव वाचकः। अयं स्फोटः दर्पणसदृशः। दर्पणस्य पुरस्तात् यदा बिम्बस्य उपस्थितिः तदैव दर्पणे प्रतिबिम्बस्य दर्शनम्। एवमेव यदा नादेन स्फोटस्य अभिव्यक्तिः तदैव अर्थप्रतीतिः इति तस्य नित्यत्वेपि न सर्वदा अर्थप्रतीतिः। स्फुट्यते अर्थः अस्मात् इति अत्र व्युत्पत्तिरपि तदनुसारेण प्रदर्श्यते। एवञ्च स्फोटः नित्यः इति कथितेपि न सर्वदा तस्माद् अर्थप्रतीतिः। भाष्यकारेण इत्थं स्फोटः कश्चन पदार्थः अतिरिक्तः वर्तते इति प्रतिपादितम्। अथवा लोकप्रसिद्धध्वनेरेव वाचकत्वं कथयति भाष्यकारः। भाष्यकारेण ध्वनेः एव शब्दत्वं गदितम्। अथवा प्रतीतपदार्थकः लोके ध्वनिः शब्दः इत्युच्यते। तद्यथा शब्दं कुरु मा शब्दं कार्षीः शब्दकार्ययं माणवकः इति ध्वनिं कुर्वन्नेव एवमुच्यते। तस्मात् ध्वनिः शब्दः इति। लोके व्यवहर्तृषु पदार्थप्रत्यायकत्वेन सुप्रसिद्धः श्रोत्रेन्द्रियग्राह्यः वर्णरूपध्वनिसमूह एव शब्दः इत्यर्थः। एवञ्च
एतादृशस्य शब्दस्य अन्वाख्यानम् अनुशासनम् अत्र आरभ्यते इति अथ शब्दानुशासनम् इति वाक्यस्य अर्थः सिद्धो भवति। अथ विषयसङ्ग्रहः। अस्मिन् पाठे महाभाष्ये पश्पशान्निकगत शब्दानुशासनशब्दविचारम् अधिकृत्य अथ शब्दानुशासनम् इत्यत्र पदद्वयं वर्तते, अथ शब्दानुशासनम् इति। तत्र अथ शब्दस्य प्रयोजनद्वयमुच्यते अत्र। एतदुत्तरं शब्दानुशासनम् इति शब्दस्य अर्थः कः, तत्र कः समासः, तत्र समासः युक्तो वा न वा, एतत् सर्वम् अत्र पाठे दृष्टं वर्तते। यद्यपि एते विषयाः अत्र विशेषतः तत्तद्ग्रन्थात् अवलोकनीयाः, एवं स्थालीपुलाकन्यायेन केचन विषयाः एव अत्र प्रतिपादिताः वर्तन्ते। धन्यवादः। नमो नमः।